पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्ष्य ननुकुर्याम विश्वं शान्तिसमन्वितम्। सर्वेभ्यः पुनरेकवारम् अत्र सन्धि वर्गे स्वागतम्। गतदिवसस्य किञ्चित् अनुवर्तनेन सह वयम् अग्रिम विषयं प्रति गच्छामः। तत्र एवमस्ति, गतदिवसे वयं अस्माकं गतदिवसस्य विषयः आसीत्, कः विषयः आसीत्? अनुनासिक सन्धि इति अनुनासिकसन्धि इति विषयः आसीत् अस्माकं गतदिवसे। तर्हि अनुनासिकसन्धिविषये वयं कानिचन उदाहरणानि अपि दृष्टवन्तः। तत्र किञ्चित् गतवर्गस्य अन्तिमसमये किञ्चित् समयाभावेन वयं किञ्चित् अग्रे तस्मिन् समये समापितवन्तः। तर्हि ततः किञ्चित् इतोपि अभ्यासान् कृत्वा यथा वयम् अद्यतन आरम्भविषयस्य अनुस्वारसन्धिः इति विषयः अस्माभिः करणीयः। तर्हि ततः पूर्वम् अनुनासिकसन्धेः कानिचन इतोपि उदाहरणानि तदा सन्ति, तदपि दर्शयित्वा अहम् अग्रिमवर्गं प्रति अग्रिमविषयं प्रति गच्छामि। तर्हि अत्र विषयः अस्ति, एतदसीत् अस्माकम् अनुनासिकसन्धिः इति। तत्र किञ्चित् अभ्यासः तस्मिन् दिने न कृतः अस्माभिः। तद्भवन्तः एकवारं पुनस्मरणाय वदामि। यदा पदान्ते स्थितेभ्यः वर्गीयव्यञ्जनेभ्यः एतदेव शृण्मः वयम्। एतद् वयं दृष्टवन्तः, तद्दिने श्रुतवन्तः च। अत्र किञ्चित् अभ्यासाः भवन्ति। उदाहरणानि एकवारं वयं पश्यामः पुनस्मरणाय। तत्र वाग्मूलम् इति अस्ति, तत्र वयं कृतवन्तः। तत्र गकारस्य स्थाने तत्र अनुनासिकः भवति चेत् वाङ्मूलम् इति भवति। तत्र एकम् उदाहरणं दृष्टवन्तः। द्वितीयम् उदाहरणं तत्र अस्ति टवर्गस्य। कथं भवति इति पश्यतु। तद् षड् अनन्तरं मयूखाः, तत्र डकारः अनन्तरं मकारः। डकारस्य स्थाने किं भवति? तत्र डकारस्य स्थाने नकारः भवति, ठठठठण इति वर्गपञ्चमः। तर्हि षण्मयूखाः इति भवति। तृतीयम् उदाहरणं तवर्गस्य अस्ति। तत्र चिदमयम् इति उदाहरणं। दकारस्य स्थाने नकारः भवति। तत्र पश्यामः वयं द म इति अस्ति। तत्र यरो अनुनासिके अनुनासिको वा इति एकं सूत्रं, तत्र प्रमाणं। तत्सूत्रमपि एकवारं वयं स्मरामः। यरो अनुनासिके अनुनासिको वा इति
सूत्रमस्ति। एतद् तवर्गस्य इतोपि एकम् उदाहरणं तत्र तद् म नक तत्र एवं तन्मात्रम् इति उदाहरणं भवति। तत्र वयं किञ्चित् उदाहरणानि दृष्टवन्तः, किञ्चित् अभ्यासानपि वयं पश्यामः, तदनन्तरम् अग्रे गच्छामः। इदानीं वयं कुर्मः, तस्य सन्धिं कुर्मः। अत्र सन्धि पदद्वयं दत्तमस्ति, वयं कथं कुर्मः इति। सम्राड् सम्राड् मनसि इति अस्ति। तर्हि कीदृशं कथं भवति इति पश्यामः वयं। सम्राण् मनसि इति तस्य उदाहरणं भवति। अनन्तरं किञ्चित् वेगेन गच्छामः। त्वग् मोचनं त्वङ्मोचनं प्रथमम् इति भवति, पश्यामः। विद्युत् नगरी विद्युन्नगरी इति भवति चतुर्थम्। तदनन्तरं मद् निवासः मन्निवासः चतुर्थम्। एवं तस्माद् नागरिकाः इति द्वितीयं। एतत् मध्ये इति द्वितीयं। वाग्नियमः, एतत् द्वित्रिवारम् इदानीम् अस्माभिः दृष्टं। वाग्नियमः। तद् मङ्गलम् तृतीयं मङ्गलम्। जगन्नाथः षड्मुखः षण्मुखः इति द्वितीयमस्ति। तर्हि एवं सन्धिविच्छेदस्य सन्धियोजनस्य एतदभूत्। वयम् अग्रिमं सन्धिविच्छेदविषयं पश्यामः एकवारं, तदपि महत्त्वपूर्णमस्ति। तत्र पश्यतु, अत्र सन्धिविच्छेदः करणीयः। जगन्नियामकः इति अस्ति। जगद् नकारस्य स्थाने दकारः भवति। जगद् नियामकः इति चतुर्थम्। इदानीं पश्यतु, षण्मासाः मासाः इति भवति। भिषङ्मित्रम् इति अस्ति। भिषङ्मित्रं द्वितीयं भवति। दिङ्मध्ये प्रथमं दिग मध्ये। मधुलिन्नमति माधुलीड नमति कीदृशमस्ति? द्वितीयमस्ति। रैट्। तन्नयनं प्रथमं। रैट्। राण्मन्दिरं जाग्रन्नागरिकः यन्मण्डलं सकृन्नष्टं द्वितीयम्। एवम् एतानि उदाहरणानि इदानीं भवतां सर्वेषाम् एकसप्ताहेन भवन्तः न विस्मृतवन्तः। योग्यम्। अग्रे गच्छामः। इदानीं पश्यतु, अत्रापि अस्माभिः सन्धिच्छेदः करणीयः। तन्नक्षत्रं बहु दूरे विद्यते इति वाक्यं। कुत्रचित् ध्वनिः आयाति, बहु ध्वनिः आयाति। कृपया कुत्रचित् पात्रप्रक्षालनादिकं चलति। ये महानसे स्थित्वा शृण्वन्ति ते कृपया भवतां म्यूट् कुर्वन्तु। अग्रे
तन्नक्षत्रं बहु दूरे अस्ति कथं भवति एतस्य पश्यामः तद् तद् नक्षत्रम् तद् नक्षत्रं राइट अग्रिमं वाक्यं पठतु वृक्षे षण्नारिकेल फलानि सन्ति षड् नारिकेलफलानि सन्ति अग्रिमं वाक्यं पर्वतान् नद्यः प्रवहन्ति पर्वतात् नद्यः पर्वतात् नद्यः प्रवहन्ति अग्रिमं राड्महीम् राइट ऋत्विक् मन्त्रान् पठति ऋत्विक मन्त्रान् राइट अग्रिम श्लोके कथं भवति इति तस्य अस्ति अग्रिमं श्लोकं पठतु मन्नाथ श्रीजगन्नाथ मद्गुरु श्रीजगद्गुरु इति वाक्यं मन्नाथ श्रीजगन्नाथ इति अत्र पश्यतु मदनाथः श्रीजगन्नाथः श्रीजगन्नाथः अग्रिममस्ति मन्निवासः वैकुण्ठः इति सर्वत्र भावयेत् इति मन्निवास तु वैकुण्ठः सर्वत्र भावयेत् इति अस्ति मद निवासः इति अस्ति तर्हि एवं एते अभ्यासाः यदा अस्माकम् अन्तिमवर्गे वयं किञ्चित् कर्तुम् अस्माभ्यं समयः न प्राप्तः आसीत् तेन सह वयम् इदानीम् अग्रे गच्छामः अग्रिमविषयं प्रति गच्छामः अग्रे अस्माकं विषयः अस्ति अनुनासिक अनुस्वार सन्धिः इति अस्माकम् अग्रिमः विषयः अनुनासिक सन्धि इति विषयः समाप्तः अस्ति तदनन्तरं पुनः अग्रिम अनुस्वार सन्धिः इति तत्र इतः अस्माभिः अग्रे गन्तव्यम् अस्ति राइट अनुस्वार सन्धिः अनुस्वारः इति भवन्तः अनुस्वार चिह्नं जानन्ति एव अनुस्वार चिह्नं तु जानन्ति अनुस्वारस्य नियमाः कुत्र कुत्र अनुस्वारः भवति अनुस्वारस्य नियमः कः इति तत्र मुख्यतः नियमः नाम तत्र व्याकरणशास्त्रे मुख्य नियमः नाम व्यञ्जने परे पदान्ते स्थितस्य मकारस्य अनुस्वारः भवति इति मुख्यः नियमः व्यञ्जने परे अपि व्यञ्जनवर्णः इति परमस्ति तर्हि पदान्ते पूर्वपदस्य अन्ते यः मकारः भवति तस्य मकारस्य अनुस्वारः भवति इति तत्र नियमः तस्य कृते महत्वपूर्णं तत्र अत्यन्तं प्रसिद्धम् एकं सूत्रमपि अस्ति तत्र एवमस्ति पश्यामः वयं तदपि एकवारं पश्यामः एतत् सूत्रमस्ति व्याकरणपाणिनेः इदं सूत्रं तस्य कृते प्रमाणं तत्र मोनुस्वारः इति सूत्रं पश्यतु मोनुस्वारः इति नियमः व्यञ्जने परे संहितायाः विवक्षायां नाम परसन्निकर्ष संहिता यदा द्वयोः शब्दयोः योजनं यत्र भवति तत्र संहिता विषये पदान्तमकारस्य अनुस्वारः भवति इति सूत्रार्थः पश्यतु एतद् सूत्रार्थः अस्ति किमस्ति व्यञ्जने परे संहितायाः विवक्षायाम् इत्युक्ते सन्धिविवक्षायाम् इति सामान्यर्थः पदान्तमकारस्य अनुस्वारः भवति इति तत्र नियमः एतत् सामान्यर्थः अस्ति तदेव यदा काशिका इति विवरणग्रन्थः काशिका इति विवरणग्रन्थे कथं दत्तमस्ति इति पश्यतु मकारस्य पदान्तस्य अनुस्वारः आदेशः भवति हलिपरतः हलि इति टेक्निकल टर्म् अस्ति हलिपरतः इत्युक्ते व्यञ्जने परे इत्यर्थः हल् इत्युक्ते
व्यञ्जनं तद्वयं जानीमः कारण वयं माहेश्वरसूत्राणि पठितवन्तः तत्र अच् इत्युक्ते स्वरः हल् इत्युक्ते व्यञ्जनं हल् परे इत्युक्ते व्यञ्जने परे इति अस्माभिः ज्ञातव्यं यदा पश्यतु तत्र एवमस्ति तत्र मकारस्य पदान्तस्य अनुस्वारः आदेशः भवति इति परतः अत्र उदाहरणं दत्तमस्ति कुण्डं हसति इति अस्ति पश्यतु कथं भवति इति तत्र कुण्डं हसति इति भवति पश्यामः वयम् एकम् उदाहरणम् अहं तत्र दर्शयामि कुण्डम् इति भवति कुण्डं हसति इति एकम् उदाहरणम् एवम् एकं शब्दं द्वयं तत्र कुण्डं हसति इति अस्ति एवं तिष्ठतु इति तत्र पश्यतु तत्र मकारः अन्ते अस्ति पदान्ते मकारः अस्ति पदान्ते मकारः अस्ति चेत् तत्र तदनन्तरं व्यञ्जनवर्णः अस्ति हसति इति व्यञ्जनवर्णः भवति तर्हि पदान्तस्य मकारस्य स्थाने किं भवति इति पदान्तस्य मकारस्य स्थाने अनुस्वारः भवति तर्हि कुण्डम् इति भवति एवम् अनुस्वारः भवति पश्यतु एवं परिष्कारः भवति अत्र मकारस्य स्थाने अनुस्वारः करणीयः भवति इति नियमः केवलं व्यञ्जने परे स्वरे परे नास्ति केवलं हलि इति उक्तं हलि इत्युक्ते मूलस्वरः इति हलि इत्युक्ते व्यञ्जने परे भवति इत्युक्ते स्वरे परे न भवति यदि स्वरं परे अस्ति चेत् न भवति किमपि परे नास्ति चेदपि न भवति तदपि ज्ञातव्यं यदा वयं वाक्यान्ते भवति यदा वाक्यान्ते भवति इति पश्यतु अहं वनम् अगच्छम् अहं वनम् अगच्छम् इति पश्यतु एकक्षणम् अत्र पश्यतु अत्र एवं भवति पश्यतु अत्र एवं भवति अत्रापि स्वरं पुरतः अस्ति इति कृत्वा एवं भवति पश्यतु कारणम् अत्र किमस्ति वनम् अगच्छम् इत्यत्र वनम् इत्यत्र मकारः अगच्छम् इत्यत्र अकारः तर्हि स्वरः अस्ति परे अस्ति इति कृत्वा तत्र किं न भवति मकारस्य स्थाने अनुस्वारः न भवति तदनन्तरं पुनः अग्रे किं भवति अग्रे तु एवं नियमः अस्ति अग्रे तु किं जातम् इदानीं फुल् स्टॉप अस्ति अत्र पूर्णविरामः इत्युक्ते तदनन्तरं किमपि नास्ति तर्हि तत्र किं भवति मकारस्य स्थाने तत्रापि मकारस्य स्थाने किं भवति तत्र मकारस्य स्थाने मकार एव भवति तत्र अनुस्वारः न भवति इति एतस्य वैशिष्ट्यम् अर्थात् केवलं हल् परे इत्युक्ते व्यञ्जने परे किं भवति तत्र मकारस्य स्थाने अनुस्वारः भवति तर्हि एतस्य नियमः मूनुस्वारः इति तत्र सूत्रं एतत् सूत्रं भवन्तः स्मरन्तु एतत् बहु सरलं सूत्रमस्ति परन्तु एतत् सर्वदा अस्माकं वाक्यरचना सन्दर्भे लेखनसन्दर्भे एतस्य महत्त्वं भवति यदा बहुशः वयं तत्र स्खलितं कुर्मः अर्थात् यत्र अनुस्वारः अनन्तरं मकारस्य स्थाने तदर्थम् एतद् अहं किञ्चित् विस्तरेण प्रतिपादितवान् तदनन्तरं वयं यथा पूर्वं तत्र इदानीं तत्र एव गच्छामः महोदय एकः प्रश्नः अस्ति उच्चारणे भेदः कः उच्चारणे कोऽपि भेदः न उच्चारणे तथा भेदः न दृश्यते महोदय कारणं यदा पश्यतु अहम् एतद् उदाहरणं दर्शितवान् पश्यतु अत्र वयं पश्यामः कुण्डं हसति इति उच्चारणमस्ति कुण्डं हसति इति वयं न वदामः मकारः दत्तः अस्ति चेदपि कुण्डं हसति इति लेखने एवं भवति लेखने भेदः भवति उच्चारणे तु अधिकं भेदः नास्ति कुण्डं हसति उभयमपि पठतु न वयं स्वयमेव पठित्वा पश्यामः प्रथमवाक्यं पठामः कथं पठामः कुण्डं हसति द्वितीयवाक्यमपि कुण्डं हसति इत्येव भवति तर्हि उच्चारणे परन्तु देवनागरी लिपि एवं अत्र भवति सत्यं
सत्यं देवनागर्यामेव भवति। अत्र लिपिभेदः लेखने एव तत्र भेदः अस्ति देवनागर्यामेव। अन्यत्र तु अहं न जानामि तावत्। यदा मम लिपि अस्ति, मलयाळलिपि अस्ति। मलयाळलिपि मध्ये तर्हि तत्र तु तथा नास्ति। तत्र तु केवलम् अनुस्वार एव तत्र भवति, अनुस्वार एव भवति तत्र। तथा सन्धि मध्ये मकारः भवति पुनः। सन्धि यदा योजयति तर्हि तत्र भवति, अन्यथा न भवति। एवं तावदेव। उच्चारणे तु अधिकभेदः नास्ति। उच्चारणे तु एवमेव मनम् अगच्छम् इत्यत्र तदेव भवति। अस्तु, अग्रे गच्छामः। इदानीम् अस्माकम् अभ्यासः। इदानीं तर्हि एषः विषयः व्यञ्जने परे पदान्ते स्थितस्य मकारस्य अनुस्वारः भवति इति वयं दृष्टवन्तः। रैट्, अग्रे गच्छामः। एतस्य वस्तुतः लेखनाभ्यासः, अत्र तु उच्चारणाभ्यासः अपेक्षया अत्र लेखनाभ्यासः भवति। तेन कारणेन वयम् एकवारं पश्यामः। रामं वन्दे इति उदाहरणं पश्यतु। अत्र अन्तिमवर्णः कः? पूर्वपदस्य अन्तिमवर्णः मकारः, उत्तरपदस्य आदिमवर्णः वकारः। तर्हि इत्युक्ते हल् अस्ति। तर्हि तत्र किं भवति? तत्र तस्मिन् स्थाने अनुस्वारः भवति। अनुस्वारः भवति चेत् एवं भवति, रामं वन्दे इति भवति। एवं तत्र इदानीं पश्यतु, अपरमेकमस्ति गुहायां तपति। गुहायां तपति इति अस्ति। तत्रापि एवमेव अस्ति, गुहायां तपति इति अनुस्वारः। एवं तत्र प्रयोगः भवति। सामान्यमेतस्मिन् विषये तावदेव। अन्यानि उदाहरणानि अपि एकवारं पश्यामः। भवता उच्चारणं करणीयमिति न दृश्यते। किमर्थम् इत्युक्ते अत्र अधिकभेदः नास्ति, केवलं लेखनभेदः अस्ति। तथापि वयम् एवम् अस्माकम् एकवारं पठामः। वयं केवलं, भवन्तः अपि वक्तुं शक्नुवन्ति, केवलं पठामः। हरिं श्रयते इति अस्ति। हरिं श्रयते इत्यस्य पुनः कथं भवति? एवं पश्यतु, मकारस्य स्थाने अनुस्वारः, हरिं श्रयते इति। एतद् वाक्यं वाक्यं शृणोतु इति अस्ति। मकारस्य स्थाने अनुस्वारः, वाक्यं शृणोतु। मालायां सूत्रम् इति अस्ति। मकारस्य स्थाने पुनः अनुस्वारः, मालायां सूत्रम्। आपणं गत्वा इति अस्ति। तत्रापि मकारस्य स्थाने एवं भवति, आपणं गत्वा इति। पुनः किमस्ति? धर्मं चर, धर्मं चर इति। एवं धर्मं चर। सत्यं वद, एवं सत्यं वद। सज्जनं मानय, तत्र किं भवति? सज्जनं मानय इति भवति। देन् सर्वं स्थानम्, अनुस्वारः, सर्वं स्थानम्। ओ, प्रश्नः अस्ति। आम्, अत्र सत्यं वद इति अस्ति। यार लाव अपि तस्मिन् स्थाने योजितं वा? कुत्र? इत्युक्ते मकार अनन्तरं यकार यार लाव भवति चेदपि अनुस्वारः महोदय, भवति वा? हल् इति उक्तवान् अहं। हल्, हल् व्यञ्जनं केवलं सर्वेषु व्यञ्जनेषु। केवलं, ओ अस्तु अस्तु, अवगतम्, इदानीम् अवगतं, क्षम्यतां। हल् इति अन्तिमसूत्रपर्यन्तम्। अन्तिमसूत्र यार हयवरट् सत्यम्, अवगतं। हातः आरभ्य वा तत्र अन्तर्भवति हल् मध्ये। अवगतम्, अवगतं, क्षम्यताम्। नगर्यां स्थित्वा इति अस्ति। फलं खादित्वा इति तत्र अस्ति। एवं एतानि उदाहरणानि अभ्यासाय दर्शयामि। दुःखं त्यज, दुःखं त्यज। तत्र दुःखं त्यज इति अनुस्वारः भवति। पापं शान्तम् इति अस्ति। तर्हि पापं शान्तम् इति रैट्, अनुस्वार मकारः। पुस्तकं पश्य, पुस्तकं पश्य। वाणीं वन्दे, तत्र अनुस्वारः। पुनः वीणां वादयति, वीणां वादयति। एवं कृत्वा इति एवम् उदाहरणानि सन्ति। तत्र एवमपि अस्ति, एक लघु अपवादनियमः अपि अस्ति। सः एवं नियमः,
ञ म ङ न न वर्गपञ्चमवर्णाः तान् वर्जयित्वा वर्गीयव्यञ्जनेषु श श स ह एतेषु परेषु किं भवति तत्र अपदान्ते स्थितस्य नकारस्य मकारस्य च अनुस्वारः भवति इति एकः नियमः। एकवारं पुनः पश्यतु। ञमगणनान् वर्जयित्वा अर्थात् वर्गपञ्चमवर्णान् परे वर्जयित्वा वर्गीयव्यञ्जनेषु परेषु वर्गीयव्यञ्जनेषु इति वयं जानीमः का च कवर्ग चवर्ग टवर्ग तवर्ग पवर्ग अर्थात् प्रतिवर्गात् चत्वारः वर्णाः ङ ञ ण नाम न भवति। पुनः श ष स ह एतेषु परेषु इत्युक्ते झल् प्रत्याहारः। एतत् सर्वं झल् इति प्रत्याहारे अन्तर्भवति। झल् प्रत्याहारः परेषु पूर्वं वयं दृष्टवन्तः पदान्ते स्थितस्य मकारस्य इति विषयः आसीत्। अस्माभिः इदानीं दृष्ट उदाहरणं किमस्ति? पदान्ते स्थितस्य मकारस्य स्थाने अनुस्वारः इति आसीत्। इदानीम् अपदान्ते स्थितस्य नकारस्य अनन्तरं मकारस्य च स्थाने किं भवति इति अनुस्वारः भवति। नकारस्य अपि स्थाने अनुस्वारः भवति, मकारस्य स्थानेपि अनुस्वारः भवति। नकारस्य स्थाने किं भवति? कुत्र स्थितस्य? अपदान्ते स्थितस्य इति अस्ति। अपदान्ते स्थितस्य पश्यतु। यदा यदा न अनन्तरं वर्गीयव्यञ्जनम् अथवा शशसः अनुस्वारः भवति। पश्यतु। यशांसि इति अस्ति। यशांसि यशः यशसि यशांसि इति अस्ति। तत्र वस्तुतः तस्य पूर्वस्थितिः एवं भवति। यशान् सि इति अस्ति। यशान् सि। तर्हि पश्यतु अत्र यशांसि इति एकं पदं। यशान् इति पदं नास्ति। यशान् इति अपदान्तमस्ति। यशान् इत्यत्र नकारः अपदान्ते अस्ति, पदान्ते नास्ति। पूर्णं पदं किमस्ति? यशांसि इति पदमस्ति। तर्हि तत्र नकारः पदान्ते नास्ति, सः नकारः मध्ये अस्ति। तर्हि तस्य नकारस्य स्थाने किं भवति? अनन्तरं सकारे परे तस्य नकारस्य स्थाने अनुस्वारः भवति। यशांसि इति भवति। यशांसि यशांसि इति भवति। एतादृश उदाहरणानि सामान्यतः शब्दानां व्युत्पत्तिकार्ये अधिकलाभाय भवति। यदा सामान्यप्रयोगेषु एतस्य अधिकलाभः नास्ति। व्युत्पत्तिसन्दर्भे यदा एकैकस्य शब्दस्य व्याकरणनियमानुसारं यदा वयं व्युत्पत्तिं दर्शयामः तत्र एतेषाम् आवश्यकता भवति। अनन्तरं पुनः अस्ति तत्र इतो पश्यतु म इति अन्ते अस्ति। म इति अस्ति अपदान्तमकारः। तत्र स्थाने वर्गीयव्यञ्जनं वा शशसः। तर्हि पश्यतु आक्रम्स्यते इति एकम् उदाहरणम्। आक्रम्स्यते इति पूर्णं पदं। तत्र आक्रम इति अस्ति। क्रम धातु आक्रम इति अस्ति। तर्हि तत्र मकारः पदान्ते नास्ति, अपदान्तमकारः। अपदान्तमकारः। तर्हि तस्य अनन्तरं पुनः तस्मात् परं सकारः। सकारः झल् प्रत्याहारस्य वर्णः अथवा किं वदामः शशसः इत्यत्र अन्तर्भवति। तर्हि तस्मिन् मकारस्य स्थाने किं भवति? अनुस्वारः भवति। पश्यतु मकारस्य स्थाने अनुस्वारः भवति। एवं भवति। आक्रम्स्यते इति भवति। तत्र आक्रम्स्यते इति मकारः एव इति न भवति। तत्र मोनुस्वारः इति नियमः न भवति। अत्र तु नियमः भिन्नः भवति। एतस्य कृतेपि व्याकरणशास्त्रे एकं सूत्रम् अस्ति। तदपि अहं केवलं दर्शयामि। यदा यदा काले भवन्तः पठन्ति तदा कदाचित् स्मरणम् आयातु इति कृत्वा तत्र किं भवति? किं सूत्रं भवति? नश्च अपदान्तात् झलि इति दर्शयामि केवलं। एतत् सूत्रमस्ति। नश्च अपदान्तस्य झलि इति एकं सूत्रं। पश्यतु अत्र एतत् सूत्रमस्ति। नश्च अपदान्तस्य झलि इति पाणिनिसूत्रम्। एतत् प्रमाणम् एतस्य कृते। तत्र तस्य विवरणमपि भवन्तः एकवारं पश्यन्तु। भवतां किञ्चित् ज्ञानाय वदामि। अपदान्तमकारस्य अपदान्तनकारस्य च
झलि परे अनुस्वारादेशः स्यात्। अहं यद् पीपीटी द्वारा यद् विवरणं करोमि तद् सामान्य भाषायां विवरणं करोमि। इयं भाषा शास्त्रीया भाषा। अत्र यदा अहम् इदानीं हाइलाइट कृत्वा दर्शितवान् अस्मि स एव नियमः, परन्तु शास्त्रीयपद्धत्या विवरणं करोति। पश्यतु, अपदान्तमकारस्य अपदान्तनकारस्य च झलि परे, झल् प्रत्याहारे परे। झल् प्रत्याहारः नाम पञ्चवर्गाणामपि प्रथमः चत्वारः वर्णाः अथवा वर्गपञ्चमं त्यक्त्वा अन्ये वर्णाः प्लस् श ष स ह एते मिलित्वा झल् प्रत्याहारस्य वर्णाः। तर्हि झल् प्रत्याहारे परे अनुस्वारादेशः भवति, अनुस्वारादेशः भवति इति उक्तम्। तत्र पश्यतु, द्वित्रि उदाहरणानि तत्रापि दत्तानि सन्ति। यदा पश्यतु, तत्र पयांसि इति उदाहरणमस्ति। पयांसि अस्माभिः पूर्वं यदस्ति तत् सर्वं किमपि द्रष्टव्यं नास्ति, अस्माभिः केवलम् एतद् द्रष्टव्यं। पश्यतु, पयान् पयान् सि इति भवति, पयान् सि इति अस्ति। पयान् सि इति भवति चेत् पयः पयसि पयांसि, तर्हि प या न इति भवति। पश्यतु, अनन्तरं सि इति भवति, पयांसि इति रूपं। पयांसि, पयः पयसि पयांसि इति नपुंसकलिङ्गरूपं। तस्य व्युत्पत्तौ एवम् आयाति। तस्य व्युत्पत्तिनियमः मया दर्शितः। पश्यतु, अत्र प्रथमं तु पयस् इति भवति, तदनन्तरं तस्य बहुवचनं, बहुवचने जस् इति प्रत्ययः भवति, तस्य प्रत्ययस्य पुनः षि इति आदेशः भवति। एवं तत्र कश्चन नियमः अस्ति, तदनन्तरं वयं पश्यामः। इदानीम् अस्माकं विषयः नास्ति, केवलम् एतस्मिन् सन्दर्भे भवन्तः पश्यन्तु। पयान् पयांसि इति भवति। इदानीं पश्यतु, इति तत्र नकारस्य स्थाने अनुस्वारः भवति, तर्हि एवं पयांसि इति रूपं भवति। पश्यतु, अत्रापि अपदान्ते नकारः अस्ति। पयान् इति पदान्ते नास्ति, पदस्य मध्ये अस्ति नकारः। पदं कदा भवति? प्रकृति अनन्तरं प्रत्ययः, एतयोः द्वयोः मेलनानन्तरमेव पदम् इति भवति। पदम् इत्यस्य लक्षणं किमस्ति? पदम् इत्यस्य लक्षणं सुप्तिङन्तं पदम् इति अस्ति। पदं नाम किं? यदा वयं भाषायां वयं वदामः वर्ड् इति वदामः, परन्तु पदमिति व्याकरणनियमानुसारं पदम् इत्यस्य निर्वचनम् अस्ति, तस्य कृतेपि नियमः अस्ति। पदं नाम किं भवति? पदं नाम पदम् इत्यस्य तत्र पश्यतु, एतत् एवं तत्र नियमः अस्ति। पदम् इत्यस्य नियमः अस्ति, सुप्तिङन्तं पदम् इति नियमः अस्ति। तदपि पाणिनिना विवक्षितमस्ति। पदं नाम नामपदानि अनन्तरं क्रियापदानि। सुबन्तं नाम सुप्तिङन्तं पदम्। सुप् प्रत्ययान्ताः शब्दाः, तिङ् प्रत्ययान्ताः शब्दाः च पदसंज्ञकाः भवन्ति इति अस्ति। तर्हि एतदेव पदम् इत्यस्य लक्षणम्। एकं तु सुप् अन्ते भवति। सुप् इति सफिक्सस्। कस्य सफिक्सस्? नामरूपाणां। तिङ् इत्युक्ते क्रियारूपाणां सफिक्सस्। एतद् यस्य अन्ते भवति तत् पदम्, तत् पदम् इति अस्ति, पदसंज्ञा। अन्यथा भवन्तः पदम् इति न जानाति, पदं नाम किम् इति न जानन्ति, तर्हि पदान्तं किम् इति कथं जानीयुः? पदम् अवगन्तव्यं, तदेव पदान्तम् अवगच्छति। यदि पदान्तम् अवगच्छति चेत् अपदान्तं नाम किम् इति अवगच्छति। एतत् सर्वम् इंटर् कनेक्टेड् अस्ति। तेन कारणेन अहम् एतद् विवरणं दत्तवान्। पदं नाम सुप्तिङन्तं पदम्, अर्थात् अन्ते सुप्रत्ययाः भवन्ति, अन्यथा तिङ् प्रत्ययाः भवन्ति, तर्हि तत् पदम् इति तस्य नाम। यदि पदान्तम् इत्युक्ते सुबन्तं तिङन्तं यत् भवति तत् तस्य अन्ते भवति, पदान्तं भवति इति केवलम् एतद् विवरणं करणीयमासीत् मया। तत्र पुनः तर्हि एतद् उदाहरणं भवन्तः पुनरपि एक उदाहरणम् अहम् अत्र दर्शितवान्। तदनन्तरम् एकं तत्र एकम् इतोपि तत्र उदाहरणमस्ति, तदपि दृष्ट्वा वयम् अग्रे गच्छामः। पश्यतु, अत्र यदा पश्यतु, नम इति अस्ति। नम, नंस्यति इति रूपं। नंस्यति, नंस्यति इति नमस्कारं करिष्यति इति लृट् लकारे भविष्यकाले। नम धातु, नमति इति वयं जानीमः।
नमति इति वयं जानीमः तस्य लृट् लकारः इत्युक्ते भविष्यकाले नंस्यति इति अस्ति। अत्र पश्यतु नमस्या इति अस्ति, नमस्याति। तर्हि नमस्याति इत्यत्र मकारस्य स्थाने अनुस्वारः कथं रूपं भवति? नंस्यति इति तत्र दृष्टमस्ति, नंस्यति इति अस्ति तत्र। एतद् उदाहरणम् अस्ति। तावदेव वक्तव्यमस्ति तस्मिन् विषये। इदानीं भवन्तः ज्ञातवन्तः एकं मकारस्य द्वित्रि उदाहरणं, कारणं एतत् सर्वं व्याकरणस्य व्युत्पत्तिसन्दर्भे एतस्य वस्तुतः भवति इति कृत्वा अहम् इतः उदाहरणानि दृष्टवान्। काशिकां पश्यतु, नकारस्य मकारस्य च अपदान्तस्य अनुस्वारादेशः भवति झलि परतः इति शास्त्रीयं विवरणं। तत्र एतानि उदाहरणानि दत्तानि सन्ति। अहं पश्यामि एतस्मिन् विषये अनुस्वारसन्धिविषये एतावद् विवरणं पर्याप्तम् इति मन्ये। तत्र वयम् एवं पश्यामः। अत्र अस्मात् पाठात् किञ्चित् कानिचन उदाहरणानि अपि पश्यामः। अनुस्वारसन्धि इति विषयः। अत्र पश्यतु, अत्र सूत्राणि अपि दत्तानि सन्ति। पश्यतु, मोनुस्वारः इति सूत्रम् अत्र अस्ति। तस्य नियमान् एकवारम् एवं मोनुस्वारः यदा पदान्ते पितात् मकारात् व्यञ्जनं परं भवति तदा मकारस्य स्थाने अनुस्वारः आदेशः भवति। पश्यतु, तदेव तत्र दत्तमस्ति। इदानीम् एकवारं तदपि दृष्ट्वा अग्रे गच्छामः। रामं वन्दे, तत्र मकारस्य स्थाने अनुस्वारः भवति। अनुस्वारस्य पुनः अनुस्वारः भवति एवं रूपं भवति। अनुस्वारः रामं वन्दे इति अस्ति। तत्र उदाहरणानि एतानि पर्याप्तानि इति मन्ये। एतत् अस्माभिः किञ्चित् अभ्यासमपि कृत्वा केवलं सरलाभ्यासः, अत्यन्तसरलाभ्यासः तत् कृत्वा अग्रिमसन्धिविषयं प्रति गच्छामः। अत्र भवन्तः वदन्तु, केवलं भवतः स्तम्भः कस्मिन् स्तम्भे सम्यक् उत्तरमस्ति इति वक्तव्यं। प्रथमस्तम्भे वा द्वितीये वा तृतीये वा चतुर्थे वा इति तत्र वाक्यं शृणोतु। चतुर्थं भवति, रैट्। इदानीं नेक्स्ट्, मालायां सूत्रं प्रथमं रैट्। नेक्स्ट्, सज्जनं मानय द्वितीयं नेक्स्ट्, वीणां वादयति प्रथमं दुःखं त्यज द्वितीयं अनन्तरं नगर्यां स्थित्वा चतुर्थं एवम्। अग्रे हरिं श्रयते द्वितीयम्। अनन्तरं किमस्ति अग्रिमं, धर्मं चर तृतीयं। नेक्स्ट् वन्, पुस्तकं पश्य प्रथमं द्वितीयं नास्ति, द्वितीय अनुनासिकमस्ति, अनुस्वारः नास्ति। आपणं गत्वा तृतीयं अनुस्वार अनुनासिकयोः चिह्ने भेदः अस्ति खलु, भवन्तः जानन्ति। अनुस्वारे केवलं बिन्दुमात्रं भवति, तत्र शून्यमात्रं भवति। अनुनासिके तु एक अर्धचन्द्राकारः भवति, तस्य उपरि शून्यं भवति। तद् किञ्चित् स्मरणे स्थापयति। अग्रिमम् अभ्यासं वयं पश्यामः। तत्रापि एवमेवं स्प्लिट् अस्ति। तत्र पश्यतु, एतस्य पश्यतु कथं भवति। कारम् इति स्प्लिट् करणीयम् अस्माभिः। अत्र कस्मिन् द्वितीयं कारम्। अहं बालः चतुर्थं सम्यक् अस्ति। कृष्णं वन्दे तृतीयं। गृहं गत्वा प्रथमं भवति। वाणीं वन्दे
द्वितीयं द्वितीय एवं कृत्वा प्रथमं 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 सत्यं वद प्रथमं एवं पापं शान्तं चतुर्थं सर्वं स्थानं प्रथमं तृतीयं प्रथमे प्रथमे सकारः नास्ति सर्वं स्थानमिति अस्ति तृतीय फलं खादित्वा द्वितीय द्वितीयं भवति अस्तु तत्र एवम् उदाहरणानि सन्ति इतोपि एकः अभ्यासः अस्ति तत्र केवलं पश्यामः अहम् अद्य शालां गच्छामि तत्र शालाम् इति भवति प्रथमम् अस्माकं प्राचीनं गृहम् अत्र अस्ति किं भवति तृतीयं भवति खलु तृतीयं भवति मम पुस्तकं सुन्दरम् अस्ति अग्रिमं वाक्यं पठतु अहं तं उपवनं नीतवान् द्वितीयं रैट् पुनः नेक्स्ट् वाक्यं छात्रः प्रश्नं पृच्छति श्लोकं पठतु धनं च मध्यमानमिच्छन्ति अग्रिमम् उत्तमामानमिच्छन्ति अत्र किं भवति सत्यम् अत्र एवं भवति मानमिच्छन्ति इति अग्रे महतां धनं प्रथमं भवति तर्हि एतावत् तत्र वयं दृष्टवन्तः एतावत् अस्माकं विषयः अत्र इदानीं वयं पुनः अग्रे गच्छामः एतावत् पर्यन्तं वयं दृष्टवन्तः इदानीं नेक्स्ट् अस्ति परसवर्णसन्धिः इति अस्ति परसवर्णसन्धिः इति अग्रिमः विषयः परसवर्णसन्धिः इति परसवर्णे किं किं भवति इत्युक्ते तत्र किं किं भवति ङ ञ ण न म अनन्तरम् अनुनासिक य ल व इति अनुनासिक य व ल य ल य व य व ल इति अस्ति तेषां तत्र भेदद्वयम् इति उक्तमासीत् वयं यदा वयं पूर्वं स्वरविषये पठितवन्तः तत्र अर्थात् तत्र अनुनासिक भेदौ इति तद् वयम् आरम्भदिनेषु पठितवन्तः यदा वयम् आरम्भे वर्णानां विषये यदा अहं प्रतिपादितवान् तदा तत्र पश्यतु तत्र नियमः कः इति एवमस्ति अनुस्वारस्य वर्गीयव्यञ्जनेषु परेषु वर्गीयव्यञ्जनं नाम यय इत्युच्यते वर्गीयव्यञ्जनं नाम यय इति कुतः आरभ्य कियत्पर्यन्तं भवति हयवरट् इत्यस्य तत्र कियत् हयवरट् इति यकारात् आरभ्य कपय इत्यस्य यकारपर्यन्तं हयवरट् इत्यस्य यकारात् आरभ्य कपय इत्यस्य यकारपर्यन्तं यय इति प्रत्याहारः यय प्रत्याहारस्य सामान्यस्वरूपेण तत्र वर्गीयव्यञ्जनेषु इति दत्तमस्ति तत्तद्वर्गस्य पञ्चमः वर्णः आदेशः भवति तत्तद्वर्गस्य पञ्चमः वर्णः आदेशः भवति अनुस्वारवर्णात् परं वर्गीयव्यञ्जनं भवति तर्हि वर्गीयव्यञ्जनस्य किं भवति पञ्चमः वर्णः आदेशः भवति अनुनासिकवर्णः तत्र आदेशः भवति यदि य अनुस्वारस्य य व ल इति परे अस्ति चेत् य व ल इति अनुनासिकः आदेशः भवति तत्र अनुनासिक यवल आदेशः भवति अनुनासिक यवल आदेशः भवति इति अस्ति पदान्ते स्थितस्य अनुस्वारस्य यदि अनुस्वारः पदान्ते अस्ति चेत् विकल्पेन आदेशः भवति
विकल्पेन आदेशः भवति इत्युक्ते उभयतापि रूपं भवति कर्तुं शक्यते इत्युक्ते मकारसहितं रूपमपि शुद्धं भवति अनुस्वाररूपमपि शुद्धं भवति उभयमपि कर्तुं शक्यते कुत्र पदान्ते यदि अनुस्वारः अस्ति चेत् तदा एकः नियमः अस्ति तत्र एवमस्ति नित्यम् अनुस्वारः अनन्तरं पुनः वैकल्पिकम् अनुस्वारः इति उभयता वयं कर्तुं शक्नुमः तर्हि नित्यम् अनुस्वारः कुत्र भवति तस्य उदाहरणं पश्यदेव भवति अनुस्वारः पूर्वं भवति तदनन्तरं वर्गीयव्यञ्जनानि तर्हि किं भवति वर्गीयव्यञ्जनानां स्थाने न ञ न न म एतेषु एकः वर्णः भवति यदा पश्यतु अत्र अंकितः इति अस्ति अंकितः अंकितः इति अस्ति अत्र पदान्तत्वं नास्ति अनुस्वारः अस्ति परन्तु पदान्ते नास्ति तर्हि किं भवति अत्र अनुस्वारस्य स्थाने कः वर्णः भवति ङकारः भवति ककारस्य स्थाने ङकारः भवति ङकारः भवति चेत् किं भवति एवं अंकितः इति अनुस्वारस्य स्थाने परसवर्णः इति उच्यते अयं समासः किं भवति परसवर्णः अर्थात् अनुस्वारस्य स्थाने परवर्णस्य सवर्णः भवति यदा तत्र स्थानम् उच्चारणस्थानम् इत्यादिकं यदा अनुस्वारस्य उच्चारणस्थानं नासिकापि अस्ति अनुस्वारस्य उच्चारणस्थानं नासिका नासिकानुस्वारस्य इति तत्र अस्ति खलु अनुस्वारस्य उच्चारणस्थानं नासिका अस्ति तर्हि तस्मिन् स्थाने यः वर्णः भवति सोऽपि अनुनासिकः एव भवति तेन कारणेन ङकारः भवति यदा पश्यतु मुञ्चति मुञ्चति इति शब्दः मुञ्चति तर्हि अनुस्वारः तर्हि तस्य अनुस्वारस्य स्थाने कः वर्णः भवति ञकारः भवति ञकारः भवति अनुस्वारस्य स्थाने वर्गपञ्चमः मुञ्चति मुण्डनम् इति अस्ति मुण्डनं मुण्डनं तत्र अनुस्वारस्य स्थाने नकारः भवति मुण्डनम् इति भवति तदनन्तरं किम् अस्ति नन्दति इति अस्ति नन्दति नन्दति इति किं भवति नन्दति इत्यस्य स्थाने नकारः भवति अनुस्वारस्य स्थाने नकारः भवति नन्दति कंपते इति उदाहरणं तर्हि कंपते इत्यस्यापि एवमेव अस्ति तत्र पकारः पकारस्य सवर्णः अत्र कः भवति पकारस्य सवर्णः नाम मकारः भवति तर्हि कंपते इति अस्ति अत्र वैकल्पिकं कुत्र कुत्र भवति विकल्पेन कुत्र कुत्र भवति इति पश्यामः यदा पदान्ते भवति चेत् अनुस्वारः वर्गीयव्यञ्जनानि ओब्लिक् या वला इति तस्य यदा वर्गीयव्यञ्जनानि ङ ञ ण नाम भवति अनन्तरं यवला भवति चेत् अनुनासिक यला भवति अस्तु त्वं करोषि अत्र वैशिष्ट्यं नाम त्वम् इति पदमस्ति पदस्य अन्ते अनुस्वारः अस्ति तदनन्तरं ककारः अस्ति तर्हि विकल्पेन परसवर्णः भवति तर्हि किं भवति त्वं करोषि इत्यपि रूपं शुद्धमस्ति त्वं करोषि इति अनुनासिक तत्र परसवर्णरूपमपि अस्ति अनुस्वाररूपमपि अस्ति उभयता भवति त्वं करोषि इति ङकारसहितं रूपमपि करेक्ट् अस्ति शुद्धमस्ति अनन्तरम् अनुस्वारसहितं वैकल्पिकनियमः एषः इतोपि पश्यामः सम्पृक्तौ इति अस्ति सम्पृक्तौ इत्यत्र पश्यामः किं भवति तत्र परसवर्णः भवति चेत् मकारः तर्हि सा म पृक्तौ सम्पृक्तौ इति रूपं भवति नेक्स्ट संयमः इत्यत्र किं भवति वयं या वर्णस्य स्थाने कः वर्णः भवति अनुनासिक या भवति चेत् एवं भवति संयमः इति भवति तत्र पश्यतु संयमः इति तत्र रूपं भवति संवत्सरः इति अस्ति संवत्सरः इत्यत्र किं भवति पश्यतु भवति संवत्सरः इति भवति संलापः तत्र एवं भवति संलापः इति भवति तर्हि एवं यावला इति उदाहरणानि सन्ति अन्यानि उदाहरणानि अपि एकवारं पश्यामः अम्बरं पश्यतु
केवलं द्रष्टव्यमेव अस्माभिः अम्बरम् इति एवं लेखनमस्ति लेखनविषयः अङ्कनं तत्र अनुस्वारस्य स्थाने ङकारः नेक्स्ट् किमस्ति अत्र इम् अनुस्वारस्य स्थाने कः वर्णः नकारः न इङ्गितम् इति भवति इङ्गितम् इति भवति नेक्स्ट् पश्यतु अङ्घ्रिः कः वर्णः भवति नकारः कस्मिन् वर्गे अस्ति इति द्रष्टव्यम् अस्माभिः प्रेङ्घा नकारः प्रेङ्घा चम्चू ञकारः चञ्चूः पञ्जरं पंचरं नकारः पंचरं पिण्डं नकारः नकारः भवति पिण्डं भवति तदनन्तरं कण्टकं नकारः भवति कण्टकम् इत्यस्य नकारः भवति तदनन्तरं पुनः कुन्तः नकारः नकारः कुन्तः इति सत्यं कुन्तः इति नकारः भवति अन्य उदाहरणानि इतोपि चित्राणि सन्ति मन्दिरं नकारः तर्हि नकारः भवति मन्दिरं संरम्भः मकारः संभवः तत्र पश्यतु संख्या इति अस्ति अनुसारस्य स्थाने ङकारः संख्या इति भवति गृहं गत्वा इति अस्ति गृहं गत्वा यत्र किं भवति गृहं गत्वा इति भवति पदान्ते अस्ति इति कृत्वा गृहं गत्वा इत्यपि शुद्धमस्ति तत्र चिन्ता नास्ति इत्थं कृत्वा एतत् सर्वं पदान्तस्य उदाहरणानि वैकल्पिकमस्ति उभयतोपि योग्यम् इत्थं कृत्वा शङ्करः एतत् पदान्ते नास्ति शङ्करः नकारः सम्बन्धः पश्यतु तत्र द्वयमस्ति द्वयः नकारः एकत्र मकारः भवति अपरत्र नकारः भवति प्रथमं तु बकारः तस्य अनुनासिकं नाम मकारः तदनन्तरं धकारः तस्य अनुनासिकं नाम नकार परसवर्णं नाम नकार सम्भ्रमः मकारः झञ्झावातः इति अस्ति झञ्झावातः इति अस्ति एवं पश्यतु अत्रापि अहं किञ्चित् एकं नियमं भवताम् अवगमनाय दर्शयामि अत्र अस्ति अनुस्वारस्य ययि परसवर्णः इति पाणिनीयं सूत्रं दर्शयामि अनुस्वारस्य ययि परसवर्णः इति तत्र सूत्रमस्ति एतत् सूत्रं किञ्चित् भवन्तः स्मरन्तु इति अस्ति अर्थात् सूत्रमस्ति अनुस्वारस्य यय तत्र यदा मया प्रतिपादितं पश्यतु अनुस्वारस्य यय वर्णे परे परसवर्णादेशः भवति इति मया उक्तं तदेव अत्रापि एतत् उदाहरणानि अपि वयं दृष्टवन्तः तत्र परसवर्णसन्धिः इति कानिचन उदाहरणानि अपि वयं पश्यामः तदनन्तरम् अग्रे गच्छामः एकक्षणम् इतोपि कानिचन उदाहरणानि अत्र नियमः अस्ति पश्यतु अत्र सूत्रमस्ति सूत्रद्वयम् अत्र अनुस्वारस्य ययि परसवर्णः इति एकं सूत्रं द्वितीयं सूत्रं तत्र अस्ति किं सूत्रमस्ति तत्र वा पदान्तस्य इति अर्थात् वैकल्पिकनियमः तर्हि सूत्रद्वयं भवता स्मर्तव्यं किम् अनुस्वारस्य ययि परसवर्णः इति नित्यम् अनुनासिकं परसवर्णः वा पदान्तस्य इत्यनेन वैकल्पिक अनुनासिक परसवर्णः भवति इति सूत्रद्वयम् अस्माभिः स्मर्तव्यमस्ति वा पदान्तस्य इति नियमद्वयम् एतस्य विवरणस्य आवश्यकता नास्ति एतद् वयं दृष्टवन्तः यदा वयं जानीमः
तत्र विवरणं तु अहं कृतवान् अस्मि, तदेव विवरणम् अत्र अस्ति। एतदपि केवलं ज्ञानाय एकवारं दर्शयामि तावदेव, अनन्तरं वयम् अग्रे गच्छामः। पर्याप्तम्। परसवर्णसन्धिः इति उच्यते। तत्र एवं नियमान् दर्शितवन्तः, पश्यन्तु भवन्तः अत्र। यदा पश्यतु त्वं करोषि संयमः संयमः इत्यादि उदाहरणानि तत्र दर्शितानि। पूर्वम् अस्माभिः दृष्टानि उदाहरणानि एव अत्र सन्ति, अन्य विशेषतया नास्ति। तत्र एतस्य अभ्यासेपि एवमेवं दृष्ट्वा गन्तव्यमस्ति। तत्र किमस्ति, प्रथमाभ्यासः यदा अम्बरम् इति, केवलं भवता स्तम्भसङ्ख्या वक्तव्या, किम् उत्तरं शुद्धम्? प्रथमं भारं वहति। पूर्णं दृष्ट्वा वदतु, ऑब्जर्वेशन तद् महत्त्वपूर्णम्। तृतीयं द्वितीयं तृतीयं करेक्ट्। आम्। संयन्ता प्रथमं इदानीं प्रथमं पश्यामः। प्रथमम् अस्ति वा? प्रथमम् अस्ति वा? चतुर्थम् अस्ति वा? तृतीय अस्तु, एकैकं सर्वं पश्यामः। संयन्ता प्रथमं नोट् करेक्ट्। इदानीं तृतीयं पश्यामः। नो, तृतीयमपि नास्ति। अग्रे चतुर्थं सम्यक्, चतुर्थं सम्यक्। रैट्। इदानीं पश्यतु, एतत् तं दत्वा चतुर्थं भवन्तः वदन्तु। तं दत्वा प्रथमं करेक्ट् अस्ति भो, प्रथममेव अस्ति खलु। पश्यतु, वयं पश्यामः बहु सरलः विषयः इति, परन्तु प्रमादः भवति। वयम् आरम्भे एतत् लघु विषयः अस्ति, एवम् एक टिम्प् करोति, किं लघु विषयः, परन्तु कुत्र सर्वत्र अस्मिन् प्रकरणे अस्माकं गुणाः बहु न्यूनाः भवन्ति। पश्यतु अग्रे, अकरोत् लज्जाम्। ओ अच्छा, एषः नियमः अस्माभिः न पठितः। रैट्। ओके, अस्तु नाम अस्तु। एतद् अग्रे गच्छतु, चिन्ता नास्ति। अहं तद् न उक्तवान् इदानीम्। तदपि अहं वदामि, तदनन्तरं पुनः एकक्षणम्। औट् आफ् सिलेबस् अस्ति। औट् आफ् सिलेबस् क्वश्चन् आगतम्। शिक्षकस्य दोषः। अहं क्वश्चन् न पाठयित्वा प्रश्नान् पृष्टवान् इति मम दोषः। अस्तु नाम, तर्हि एवमस्ति नियमः। अवर्गस्य लकारे परे लकारादेशः भवति इति एकः नियमः। किमस्ति? तवर्गस्य एवमस्ति नियमः। लकारे परे तवर्गाद् लकारे परे किं भवति? तवर्गस्य लकारादेशः भवति। तत्र नकारस्य अनुनासिक लकारोऽपि भवति। यदि नकारः भवति अन्तिमवर्णः तवर्गे त द ता धा द ध, एते वर्णाः एतेषु परेषु लकारादेशः भवति। अनन्तरं नकारः यदि भवति तस्मिन् स्थाने अनुनासिक लकारः भवति। पश्यतु, तवर्गः प्लस् किं भवति? तवर्गः प्लस् ल, तर्हि ल अपि भवति, एतदपि भवति। पश्यतु, तद् लयः तल्लयः एवं भवति, लकारः भवति। पश्यतु, अनन्तरं पठन् लिखति। पठल् लिखति। किं भवति? नकारस्य स्थाने नकारस्य स्थाने एवं भवति। पठन् लिखति इति भवति, एवं प्रयोगः भवति। पठन् लिखति इति प्रयोगः। पठन् लिखति। लेखनमपि पश्यतु, लेखनं महत्त्वपूर्णं। लेखनं कथमस्ति इति पश्यतु तत्र।
अग्रिम उदाहरणानि अपि पश्यामः वयं। कानिचन उदाहरणानि सन्ति। चलत् लाङ्गलम् इति अस्ति। चलत् लाङ्गलम् तकारस्य स्थाने कथं चलल्लाङ्गलम् इति प्रयोगः। चलल्लाङ्गलम्। पतत् लेखनी कथं भवति? पदल्लेखनी इति भवति। पदल्लेखनी इति। जहत् लक्षणा जहल्लक्षणा जहल्लक्षणा इति भवति। अनन्तरं किमस्ति? गच्छन् लक्ष्मण लक्ष्मणः गच्छन् लक्ष्मणः गच्छन् लक्ष्मणः एवमस्ति। विलसत् लङ्का विलसल्लङ्काः। गर्जन् लङ्केश्वरः गर्जल्लङ्केश्वरः एवं गर्जन् लङ्केश्वरः इति। वदन् लज्जितः वदल्लज्जितः वदल्लज्जितः एवं। जनान् लब्ध्वा जनाल्लब्ध्वा एवं। जगत् लयः जगल्लयः ललत् ललन्तिका ललन्तिका ललल्ललन्तिका इति भवति। ललल्ललन्तिका इति भवति। तोर्लि इति तस्य नियमः। तोर्लि इति तस्य नियमः। तत्र तोर्लि इति अस्ति। तत्र एकं सूत्रमस्ति। तद् एवं समयः जातः अहं जानामि। तोर्लि इति पश्यतु। तत्र एवं तस्य सूत्रमस्ति। पाणिनीयनियमेषु अयं नियमः तोर्लि इति सूत्रं। तोः लि इति पदच्छेदः। तोः लि। तत्र तवर्गस्य लकारे परे संहितायां परसवर्णः भवति इति तस्य अर्थः। पश्यतु। तवर्गस्य लकारे परे संहितायां परसवर्णः भवति इति तत्र विषयः। एतस्य कानिचन उदाहरणानि सन्ति। तद् वस्तुतः अनन्तरम् अग्रिमवर्गे पश्यामः। तेन सह ङमुडागमसन्धि इति अग्रिमा सन्धि। तद् वयम् अग्रिमसप्ताहे भवतां शुक्रवासरे अग्रिमे शुक्रवासरे सायङ्काले वयं पश्यामः। इदानीम् अत्र स्थगयामि। मङ्गलश्लोकं वदामः। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।